वृद्धायाः चातुर्यम्। आसीत् चित्रपुरं नाम नगरम्। नगरं तत् पर्वतस्य समीपे आसीत्। पर्वतस्य शिखरप्रदेशे गहनम् अरण्यमासीत्। तस्मात् प्रदेशात् नैकवारं जनैः घण्टानादः श्रुतः, किन्तु न कोऽपि दृष्टः तत्र। अतः पर्वते प्रायः कश्चन राक्षसः स्यात् इति जनाः अमन्यन्ते। अथैकदा कश्चन चौरः एकां घण्टां चोरयित्वा वनं गतः। तत्र सः व्याघ्रेण हतः। तदा सा घण्टा वने एव अपतत्। अन्यस्मिन् दिने केचन वानराः तत्र आगच्छन्। कुतूहलेन तां घण्टां हस्ते अधारयन् अधुन्वन् च। अकस्मादेव घण्टानादः उदभवत्। घण्टानादेन चकिताः ते वानराः पुनः पुनः घण्टाम् अधुन्वन् घण्टानादं च अकुर्वन्। चित्रपुरस्थाः नागरिकाः वारं वारं पर्वतस्य शिखरप्रदेशात् घण्टानादम् आकर्णयन्। भयाकुलाः ते सर्वे अचिन्तयन्, नूनं शिखरप्रदेशे घण्टाकर्णः नाम राक्षसः अस्ति, यः मनुष्यान् खादति अनन्तरं घण्टां च वादयति। एवं च भीताः पौरजनाः अन्यत्र गन्तुं प्रारभन्त। तदा चिन्ताकुलः नृपः राज्ये घोषणां करोति, यः घण्टाकर्णं नाशयेत् तस्मै विपुलं सुवर्णं यच्छामि अहम् इति। तत् श्रुत्वा एका वृद्धा वनं गता। तत्र सा कञ्चित् कालं निवृत्तमतिष्ठत्। वानराः एव घण्टां वादयन्ति इति सा अपश्यत्। तद्दृष्ट्वा तया एकः उपायः चिन्तितः। अन्येद्युः सा वानराणां कृते मधुराणि फलानि अनयत्। यावत् ते वानराः फलभक्षणे मग्नाः तावदेव सा वृद्धा तां घण्टाम् आदाय नगरम् आगच्छत्। राजप्रासादं प्राप्य सा अवदत्, राजन्, घण्टाकर्णः हतः मया। तत् श्रुत्वा भूपः अतीव आनन्दितः। बाढं बाढं, पौरजनानां समस्या दूरीकृता त्वया। भृशं प्रीतोऽस्मि मातः। इत्युक्त्वा सः वृद्धायै प्रभूतं सुवर्णम् अयच्छत्। ततः प्रभृति पौरजनाः घण्टारवं न आकर्णयन्। भयमुक्ताः ते सर्वे नगरं प्रत्यागच्छन् सुखेन अवसन् च।